सहस्रजीरुषा पुरुषः सहस्राक्षाय स्वाहा अनन्ताय स्वाहा गोविन्दाय स्वाहा शैलाधिपये वदैव तन्नः वृषभाधीश्वरये वदैव तन्नः वनिशैलाधिपये वदैव तन्नः भगवान् वेङ्कटये वदैव तन्नः श्री श्रीनिवासः परदैव तन्नः श्री श्रीनिवासः परमहंसनन्नः श्री श्रीनिवासः कुलदैव तन्नः श्री श्रीनिवासः परमहंसतिर्नः वक्राध्ये वीरलक्ष्मीः हृदय सरसिधे भूतकारुण्यलक्ष्मीः खड्गाग्रे शौर्यलक्ष्मीः निखिलगुणगणाडम्बरे कीर्तिलक्ष्मीः सर्वाङ्गे सौम्यलक्ष्मीः भयतु विभयतां सर्वसाम्राज्यलक्ष्मीः श्रीर्वक्षस्वमायुष्यमारोग्यमाविधाध्योपामानं महीयते धान्यं धनं पशुं बहुकीर्तिलाभं शतसंवत्सरं दीर्घमायुः शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठते